वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते स्वागतं व्याहरामः। मम नामधेयं जे रामकृष्णः इति। तिरुपतिस्थ राष्ट्रीय संस्कृत विद्यापीठस्य व्याकरणविभागे आचार्योऽस्मि। सम्प्रति ईपीजी पाठशालायाः क्रममाश्रित्य लवान्निक महाभाष्यस्य प्रथमे आह्निके पाठः प्रचलति। अद्यतन पाठस्य मुख्यांशाः भवन्ति शब्दार्थ संबंधे इत्यत्र विग्रह विचारः। नाम सिद्धे शब्दार्थ संबंधे इति भगवतः कात्यायनस्य आद्यं वार्तिकं। तत्र द्वितीयं पदं यद्वर्तते शब्दार्थ संबंधे इति तत्र विग्रह विचारः क्रियते। तदनन्तरं द्रव्यं पदार्थः इति पक्षः निरूप्यते। ततः परम् आकृतिः पदार्थः इत्यपि पक्षः निरूप्यते। ततः नित्यत्वं नाम किम् इति नित्यत्वस्य लक्षणं निरूप्यते। अस्मिन् अवसरे बौद्धार्थस्वीकारस्य आवश्यकता अस्ति सर्वेषाम् इति सप्रमाणं निरूप्यते। एवं शब्दः अर्थः सम्बन्धश्च नित्यः इत्यत्र लौकिकदृष्टान्तपुरस्सरेण प्रामाण्यं प्रतिपाद्यते। अत्र अस्य पाठस्य उपोद्घाततया किञ्चिदेव वक्तुमभिलषामि। शब्दार्थसम्बन्धानां नित्यत्वं पूर्वतने पाठे प्रतिपादितं। नाम सिद्धे शब्दार्थसम्बन्धे इति वार्तिकमाश्रित्य यः पाठः प्रागतीतः तत्र एतेषां त्रयाणामपि शब्दस्य अर्थस्य सम्बन्धस्य च नित्यत्वं पूर्वतने पाठे प्रतिपादितम्। आकृतिपक्षे त्रयाणां पृथक्त्वेन विग्रहः स्वीकृतः। नाम सिद्धे शब्दे, सिद्धे अर्थे, सिद्धे सम्बन्धे च इति शब्दस्य अर्थस्य सम्बन्धस्य एतेषां त्रयाणामपि पार्थक्यम् अङ्गीकृतम् आकृतिपक्षे। व्यक्तिपक्षे तु अर्थात् द्रव्यपक्षे तु त्रित्वमत्र नास्ति, केवलं द्वित्वमेव। नाम शब्दः अर्थसम्बन्धः इति। नाम सिद्धे शब्दे सिद्धे अर्थसम्बन्धे च इति। अर्थसम्बन्धः इत्येक एव अंशः। आकृतिपक्षे तु एतेषां त्रयाणां पार्थक्यं सिद्धे शब्दे, सिद्धे अर्थे, सिद्धे सम्बन्धे च इति एकैकस्यापि पार्थक्यम् आकृतिपक्षे। व्यक्तिपक्षे तु अंशद्वयमेव। कथं शब्दः अर्थसम्बन्धश्च सोऽपि विषयः अत्र प्रतिपाद्यते। अथवा व्यक्तिपक्षे इव जातिपक्षेऽपि विग्रहः सुकरः इति। नाम व्यक्तिपक्षे यथा शब्दः अर्थसम्बन्धश्च इति द्वौ अंशौ गृहीतौ, एवं जातिपक्षेऽपि एवमेव विग्रहः कर्तुं शक्यते। अस्मिन् अवसरे किं नाम नित्यत्वम् इति नित्यत्वस्य विचारः महता ग्रन्थेन विचारितः। अत्रैव सन्दर्भे बौद्धार्थस्य आवश्यकता अस्ति। नाम बाह्यः पदार्थः अस्माभिः द्रष्टुं शक्यते वा न वा कदाचित्, किन्तु बौद्धार्थस्तु शशशृङ्गादौ अंगीकर्तव्येव।
ततः शब्दार्थसम्बन्धानां नित्यत्वं दृढं व्यवस्थाप्यते नाम एतेषां सर्वदा नित्यत्वमेव इति दार्ढ्येन व्यवस्थाप्यते अस्मिन् पाठे। शब्दार्थसम्बन्धे इत्यत्र विग्रहे एवं रीत्या शङ्का कृता। कथम् इत्युक्ते अथ कं पुनः पदार्थं मत्वा एष विग्रहः क्रियते सिद्धे शब्दे अर्थे संबंधे च इति शंका कृता। अथ इत्युक्ते इतः प्राक् भाष्ये आकृतिः द्रव्यं च पदार्थः इति निरूपितं तदनु कं पुनः पदार्थं मत्वा इत्युक्ते द्रव्यं पदार्थः एवं आकृतिः पदार्थ इति पक्षद्वयं पूर्वमङ्गीकृतं। सम्प्रति शब्दे अर्थे संबन्धे च इति तयोर्द्वयोः पक्षयोर्मध्ये कतरं पक्षमाश्रित्य एवं विग्रहः क्रियते। अत्र एष विग्रहः इत्युक्तम्। एष विग्रहः इत्युक्ते वक्ष्यमाणः विग्रहः इत्यर्थः। सिद्धे शब्दे अर्थे संबंधे इत्याकारकः वक्ष्यमाणः विग्रहः कथं क्रियते कथं स्वीक्रियते इति प्रष्टुः आशयः। तदानीं सिद्धान्तिना उक्तं नाम आकृतिः पदार्थः इति पक्षं स्वीकृत्य सिद्धान्तिना प्रोक्तम् आकृतिमित्याह कुत एतत् आकृतिरिहि नित्या द्रव्यमनित्यं। भोः तव शंका अस्ति सिद्धे शब्दे सिद्धे अर्थे सिद्धे संबंधे नाम त्रयाणां शब्दस्य अर्थस्य संबंधस्य च पृथक्त्वेन विग्रहः यः प्रदर्श्यते कस्मिन् पक्षे अयं विग्रहः इति किल आकृतिपक्षे अयं विग्रहः। आकृतिम् इत्युक्ते जातिः पदार्थः इत्याह इति ब्रवीति नाम आकृतिं पदार्थत्वेन मत्वा एवं रीत्या विग्रहः स्वीक्रियते। कुत एतत् नाम कस्माद्धेतोः जातिपक्षः अत्र स्वीक्रियते इति चेत् तत्रैव समाधानमुक्तम्। आकृतिः नित्या नाम जातिरेव नित्या द्रव्यमनित्यं तथा च जातिः पदार्थः इति पक्षे पूर्वोक्तरीत्या शब्दे अर्थे संबंधे च इति त्रयाणां पृथक्तया ग्रहणं भवति। नाम सिद्धे शब्दे सिद्धे अर्थे सिद्धे संबंधे च इति यः विग्रहः सः जातिः पदार्थ नाम आकृतिः पदार्थः इति पक्षे एवं विग्रहः स्वीक्रियते इत्यर्थः। पुनः शंका अथ आकृतिपक्षे यदि पूर्वोक्तः विग्रहः पूर्वोक्तरीत्या नाम शब्दे अर्थे संबंधे च जातिपक्षे एवं विग्रहः स्वीक्रियते चेत् तर्हि द्रव्ये पदार्थे नाम द्रव्यं पदार्थः इति पक्षे कथं नाम केन प्रकारेण विग्रहः कर्तव्यः नाम विग्रहः स्वीकर्तव्यः। भवता उक्तम् आकृतिपक्षे एवं रीत्या नाम त्रयाणां पार्थक्येन विग्रहे प्रदर्शनं क्रियते सत्यम् अंगीकुर्मः। तर्हि व्यक्तिपक्षे कथं विग्रहः क्रियते इति चेत् भाष्यकृता समाधानमुक्तं सिद्धे शब्दे अर्थसंबंधे च इति नित्यो हि अर्थवतामर्थैरभिसंबन्धः। अस्माभिः उपोद्घाते पूर्वमुक्तं व्यक्तिपक्षे शब्दे अर्थसंबंधे च इति द्वावेव अंशौ पृथक्तया गृह्येते इति तदेव आश्रित्य अत्र उक्तं सिद्धे शब्दे
सिद्धे अर्थसम्बन्धे च इति नाम अस्मिन् पक्षे शब्दे अर्थे सम्बन्धे इति त्रयाणां पृथक्तया ग्रहणं नास्ति किन्तु द्वयोरेव सिद्धे शब्दे अर्थसम्बन्धे च। कुतः इत्युक्ते नित्यो हि अर्थवताम् अर्थैरभिसम्बन्धः अर्थः सम्बन्ध इति पृथक् वक्तव्यस्य आवश्यकता नास्ति। अर्थः अस्ति इत्युक्ते अर्थवताम् अर्थैरभिसम्बन्धः नित्य एव इति नाम द्रव्यं पदार्थः इति पक्षे अयं विग्रहः वक्तव्यः। अत्र युक्तिः का नाम आकृतिपक्षे तु त्रयाणां पृथक्तया ग्रहणं व्यक्तिपक्षे तु द्वयोरेव कां युक्तिम् आश्रित्य एवं विग्रहः क्रियते इति चेत् अर्थवतां शब्दानां नाम अर्थः येषाम् अस्ति इति अर्थवन्तः अर्थवन्तः के भवन्ति शब्दाः शब्दानामेव अर्थः भवति अतः अर्थवान् भवति शब्दः। एतावता भाष्ये अर्थवताम् इत्यस्य शब्दानाम् इत्यर्थः। तदनन्तरम् अर्थैः इत्युक्ते तत्तदर्थैः नाम गवादयः ये शब्दाः भवन्ति तेषां शब्दानां ये अर्थाः तैः अर्थैः अभिसम्बन्धः नाम सम्बन्धः नित्यो हि नाम नित्य एव हि शब्दः एव अर्थकः। अतएव नाम अर्थवताम् इत्युक्ते शब्दानाम् अर्थैः इत्युक्ते तत्तत् शब्दवाचैः अर्थैः अभिसम्बन्धः नित्य इति हेतोः अर्थसम्बन्धः इति एक एव अंशः स्वीक्रियते न तु अर्थः इति पृथक् सम्बन्धः इति पृथक् इति न स्वीक्रियते। सम्प्रति दृष्टान्तपुरस्सरं द्रव्यं पदार्थः इति पक्षः निरूप्यते। भगवता भाष्यकृता प्रोक्तम् अथवा द्रव्ये पदार्थे एष विग्रहो न्याय्यः सिद्धे शब्दे अर्थे सम्बन्धे च इति। अत्र किञ्चित् अस्माभिः सुष्ठु स्मर्तव्यं पूर्वम् आकृतौ पदार्थे एष विग्रहः इत्युक्त्वा सिद्धे शब्दे अर्थे सम्बन्धे च इति त्रयाणां पृथक्तया ग्रहणमुक्तम्। सम्प्रति तद्विपरीततया अत्र पुनः भगवता भाष्यकृता प्रोच्यते यथा अथवा द्रव्ये पदार्थे एष विग्रहो न्याय्यः नाम जातिः पदार्थः इति पक्षे यः विग्रहः प्रदर्शितः सः विग्रहः वस्तुतः व्यक्तिः पदार्थः इति पक्षे न्याय्यः इति। तत्र पूर्वं किमुक्तं नाम व्यक्तिः पदार्थ इति पक्षे सिद्धे शब्दे सिद्धे अर्थसम्बन्धे च इति द्वौ एव अंशौ स्वीकृतौ शब्दः अर्थसम्बन्धः इति। इदानीमयं वदति न तथा न आकृतिः पदार्थ इति पक्षे यथा त्रयाणां पार्थक्येन ग्रहणं तद्वत् द्रव्ये पदार्थे अयं विग्रहः न्याय्यः इति। कुतः इति चेत् द्रव्यं हि नित्यम् आकृतिरनित्या कथं ज्ञायते। अत्र किञ्चित् पश्यन्तु पूर्वम् आकृतिर्हि नित्या द्रव्यमनित्यम् इति इदानीं द्रव्यं हि नित्यम् आकृतिरनित्या इत्युच्यते। अत्र द्रव्यस्य नित्यत्वं कथम् इति चेत् दृष्टान्तः दीयते। एवं हि दृश्यते लोके मृत् कयाचित् आकृत्या युक्ता पिण्डः भवति। मृत्तिका कयाचित् आकृत्या युक्ता सति पिण्डः नाम आकृतिवान् भवति। पिण्डाकृतिम् उपमृद्य घटिकाः क्रियन्ते। घटिकाकृतिम् उपमृद्य कुण्डिकाः क्रियन्ते। नाम
ద్రవ్యంతు మృత్తికా ఏవ ఆకృతిస్తు కదాచిత్ పిండాకృతి భవతి, కదాచిత్ ఘటికాకృతి భవతి, కదాచిత్ కుండికాకృతి భవతి. అనేన కిం జ్ఞాయతే ద్రవ్యం నిత్యం నామ మృత్తికా నిత్య. తస్యాః మృత్తికాయాః అథవా మృదః యా ఆకృతిః సా తు భిన్నా భిన్నా భవతి ఇతి హేతోః ఏనం లౌకిక దృష్టాంతం సమాశ్రిత్య ద్రవ్యం హి నిత్యం ఆకృతి అనిత్యా ఇది సదృష్టాంతం ప్రతిపాదితం. తథా నామ అత్ర ద్రవ్యం పదార్థః ఇత్యత్ర ఏతావత్ పర్యంతం మృద్దృష్టాంతః మృత్తికా దృష్టాంతః ప్రదర్శితः. సంప్రతి సువర్ణ దృష్టాంతః ఉచ్యతే. తథా నామ పూర్వవత్ మృత్తికా దృష్టాంత ఇవ సువర్ణం కయాచిత్ ఆకృత్య యుక్తం పిండః భవతి. పిండాకృతిం ఉపమృద్య రుచకాః క్రియంతే. రుచకాకృతిం ఉపమృద్య కటకాః క్రియంతే. కటకాకృతిం ఉపమృద్య స్వస్తికాః క్రియంతే. పునరావృత్తః సువర్ణపిండః పునః అపరయా ఆకృత్యా యుక్తః ఖదిరాంగరసవర్ణే భవతః. ఆకృతిః అన్యా చ భవతి. ద్రవ్యం పునస్తదేవ ఆకృత్యుపమర్దేన ద్రవ్యమేవ అవశిష్యతే ఇతి. అత్ర సువర్ణ దృష్టాంతః యథా మృత్తికా దృష్టాంత తద్వత్ సువర్ణం కయాచిత్ ఆకృత్య యుక్తం పిండః భవతి. స్వర్ణం స్వర్ణకార సకాశగత్వం తత్ర కాచన ఆకృతిః తత్ర సంపాదిత సువర్ణస్య. అనంతరం ఈ లౌకికోయం వ్యవహారः సర్వైరపి జ్ఞాయతేవ. యది కదాచిత్ తదాభరణం నేష్టం అన్యాదృశం ఆభరణమిష్టం చేత్ పిండాకృతిం ఉపమృద్య రుచకాః క్రియంతే నామ ఆభరణాంతరం. తత్రాపి యది పునః అన్యత్వమపేక్షతే తర్హి రుచకాకృతిం ఉపమృద్య కటకాః క్రియంతే. కటకాకృతిం ఉపమృద్య పునః యది బుద్ధిః అన్యా భవతి చేత్ స్వస్తికాః క్రియంతే. పునరావృత్త సువర్ణపిండః అపరయా ఆకృత్యా యుక్తః ఖదిరాంగార సవర్ణే భవతః. పూర్వోక్తయా రీత్యా ఆకృతిః అన్యా చ భవతి. ద్రవ్యం తు సువర్ణం తు ఏకమేవ. ఆకృతేః ఉపమర్దేన పునః సువర్ణమేవ అవశిష్యతే ద్రవ్యమే అవశిష్యతే ఇతి ద్వితీయేనాపి దృష్టాంతేన ద్రవ్యమేవ నిత్యం ఆకృతిః అనిత్యా ఇతి బోధ్యతే. ఇదానీం ఏతాభ్యాం ద్వాభ్యామపి దృష్టాంతాభ్యాం ఆకృతేః భిన్నత్వేపి ద్రవ్యం తు తదేవ నామ తత్ర వికృతిః నాస్తి ఇది హేతోః ఆకృతిః అనిత్యా ద్రవ్యం నిత్యం ఇది లభ్యతే. అత్ర యద్యపి శంకాయాతి భోః ఘటాది ద్రవ్యం యద్వర్తతే తత్ కథం నిత్యం భవతి ఇది. కుతః ఇత్యుక్తే యజ్జన్యం తత్ అనిత్యం ఇతి. ఘటాదయః పదార్థాః సర్వేపి జన్యాః. ఘటాది ద్రవ్యస్య కథం వా నిత్యత్వం. సంప్రతి శంకాయాతి ద్రవ్యం నామ జన్యం భవతి అతః ఘటాది ద్రవ్యస్య జన్యస్య కథం వా నిత్యత్వం ఇది. అత్ర సమాధానముక్తం అసత్యోపాధ్యవచ్ఛిన్నం బ్రహ్మతత్వం అత్ర ద్రవ్యశబ్దవాచ్యం. భోః ద్రవ్యం నిత్యం ఇది యత్ అస్మాభిః ప్రతిపాద్యతే అత్ర ద్రవ్యశబ్దేన లౌకికం ద్రవ్యం న స్వీకర్తవ్యం కింటు అసత్యోపాధ్యవచ్ఛిన్నం బ్రహ్మతత్వం అత్ర ద్రవ్యశబ్దవాచ్యం. నామ ద్రవ్యశబ్దేన బ్రహ్మతత్వం ప్రతిపాద్యతే.
तच्च ब्रह्मतत्त्वं सर्वदापि नित्यमेव भवति स च उपाधिः कंबुग्रीवादिमदाकारः तदेव ब्रह्मतत्त्वं कदाचित् कंबुग्रीवाकारतया कदाचित् अन्यया आकृत्या च भवति इति। जातिः आकृतिश्च भिन्ने पूर्वम् आकृतिः जाति इत्यनयोर्द्वयोः पर्यायत्वं स्वीकृतं किन्तु सूक्ष्मतः परिशील्यमाने जातिः अन्या आकृतिश्च अन्या इति। अतएव जात्याकृतिव्यक्तयः पदार्थः इत्युक्तं न्यायसूत्रकारेण गौतमेन। तत्र सूत्रं पश्यामः जातिश्च आकृतिश्च व्यक्तिश्च जात्याकृतिव्यक्तयः इति। नाम जात्यपेक्षया आकृतिः अत्र पृथक्तया स्वीकृता। अनेन किं ज्ञायते जातिः अन्या आकृतिश्च अन्यः इति। तर्हि आकृतिर्नाम तच्छब्दार्थः कः इत्युक्ते अवयवसंस्थानम् इत्यत्र उक्तम्। इत्थम् अत्र पक्षे जातेः नित्यत्वम् उक्तम्। अतः अत्र द्रव्यम् इत्युक्ते लौकिकं द्रव्यं नास्ति ब्रह्मतत्त्वम् अत्र स्वीक्रियते इति। इदानीं द्रव्यं पदार्थः इति एतावत्पर्यन्तं निरूपितं। पुनः आकृतिः पदार्थः इति पक्षः इत्थं निरूप्यते। आकृतावपि पदार्थे एष विग्रहो न्याय्यः सिद्धे शब्दे अर्थे संबंधे च। ननु चोक्तम् आकृतिः अनित्या इति नैतदस्ति नित्या आकृतिः। कथं न क्वचित् उपरता इति कृत्वा सर्वत्र उपरता भवति द्रव्यान्तरस्थात् उपलभ्यते एव इति। अत्र वस्तुतः अध्येतॄणां शङ्का याति। पूर्वम् आकृतिः पदार्थ इति पक्षः निरूपितः। तं पक्षमाश्रित्य शब्दार्थसम्बन्धी इत्यत्र विग्रहः प्रोक्तः। तथा विग्रह आकृतिपक्षे न भवति द्रव्यपक्षे तथा विग्रह स्वीकर्तव्यः इत्युक्तम् अङ्गीकृतं। पुनः इदानीम् उच्यते आकृतावेव पदार्थे एष विग्रहो न्याय्यः। किमत्र अस्माभिः कथं स्वीकर्तव्यम् इत्युक्ते किमपि नास्ति। आकृतिः अन्या जातिश्च अन्या इति पक्षमाश्रित्य भाष्यकाराणां ग्रन्थः प्रवृत्तः। अतः अत्र श्रोतॄणाम् अथवा अध्येतॄणां शङ्का याति। किं भोः कदाचित् आकृतिः नित्या इत्युच्यते कदाचित् द्रव्यं नित्यम् इत्युच्यते पुनः नैव आकृतिः नित्या कथम् अत्र अस्माभिः स्वीकर्तव्यम् इति चेत् भाष्यकाराणाम् अयमाशयः। आकृतिग्रहणेन जातेरेव ग्रहणम् अत्र पक्षे अन्यदिदं मतम्। नाम आकृतिः इत्युक्ते केषाञ्चिन् मते अवयवसंस्थानम् अन्येषां मते तु आकृतिर्नाम जातिरेव पर्यायत्वम्। आकृतेः अनित्यत्वशङ्का तु न कार्या। सा आकृतिः नित्यैव। पूर्वमुक्तम् आकृतिः नाम जातिः अन्या आकृतिः अन्या इति। सा आकृतिः नित्यैव यतः क्वचित् उपरता नाम अनभिव्यक्ता इति हेतोः सर्वत्र अनभिव्यक्ता न भवति। नाम क्वचित् तस्याः अनभिव्यक्तत्वेपि अन्यत्र अभिव्यक्तत्वं भवत्येव। अतएव द्रव्यान्तरे इत्युक्ते अन्यस्मिन् द्रव्ये तु उपलभ्यते एव। नाम सर्वदा समानाकार परामर्शदानेन आकृतेः ध्रुवत्वात् नित्यत्वमेव। पुनः पुनः इदमुच्यते अत्र आकृतिर्नाम जातिः इत्यर्थः। अतः भाष्यकाराणां पंक्तिषु अस्माभिः शङ्का न कार्या। यद्यपि शङ्का आयाति किन्तु शङ्कायाः वारणं तैरेव कृतमिति हेतोः नास्ति कश्चन क्लेशः। अनन्तरं नित्यत्वस्य अन्यदपि लक्षणमुक्तम्। अथवा नेदमेव नित्यलक्षणं ध्रुवं
కూటస్థం అవిచాలి అనపాయోపజన వికార్యనుత్పత్త్యవృద్ధ్యవ్యయయోగి ఇతి యత్ తదేవ నిత్యం ఇతి న కిం తర్హి తదపి నిత్యం యస్మిన్ తత్వం న విహన్యతే అత్ర అన్యదపి నిత్యం ఇతి వర్తతే కిం పునస్తత్ తద్భావస్తత్వం ఆకృతావపి తత్వం న విహన్యతే ఆకృతి పక్షేపి తత్వం న విహన్యతే ఇతి అత్ర భాష్యకారాణం ఆశయః ప్రదర్శ్యతే అవయవ సంస్థాన రూపాయాః జాతి వ్యంజికాయాః ఆకృతేః పూర్వముక్తం నామ ఆకృతిర్నామ అవయవ సంస్థానం ఇదం అవయవ సంస్థానం జాతిం వ్యంజయతి అతః అవయవ సంస్థాన రూపాయాః జాతి వ్యంజికాయాః ఆకృతేః యావద్వ్యవహార కాలం మధ్యే మధ్యే ఉత్పత్తౌ నాశేపి నామ అవయవ సంస్థానస్య కదాచిత్ ఉత్పత్తిః కదాచిత్ నాశః స్యాత్ చేదపి ప్రకారాంతరేణ తస్య నిత్యత్వం ప్రతిపాద్యతే అస్మిన్ పక్షే ధ్రువం కూటస్థం ఇతి విచాలః నామ రూపాంతరాపత్తిః యథా పయసః దధ్యాది రూపత నామ అద్య పయోరూపేణ యద్ద్రవ్యం వర్తతే తత్ కించిదివ దధ్రః యోజనేన సమయాంతరే సాయం వా నోచేద అన్యస్మిన్ దినే వా దధిరూపత ఆయాతి తదేవ విచాలత్వేన స్వీకరితి రూపాంతరాపత్తిః ఇతి ఏవం స్థితి అత్ర ప్రసంగాత్ కించిదుచ్యతే ఇదంతు ప్రాయః మన్యే సర్వేషాం శాస్త్రకారాణం సమ్మతం స్యాత్ విశిష్య నిరుక్త శాస్త్రకారాణం తత్ర సమ్మతం వర్తతే కిమిదం ఇత్యుక్తే యస్య కస్యాపి వస్తునః లోకే షడ్భావవికారాः ప్రసిద్ధాः సంతి యథా జాయతే నమ ఉత్పద్యతే ఇత్యర్థः ద్వితీయः వికారः అస్తి నమ విద్యతే తృతీయः వికారः విపరిణమతే నమ పరిణతిం భజతే చతుర్థः వికారः వర్ధతే నమ వృద్ధిం భజతే పంచమः వికారः అపక్షీయతే నమ మృత్యూన్ముఖతామాయాతి ప్రాప్నోతి షష్ఠः నశ్యతి నమ వినాశతామాప్నోతి इति षड्भावविकाराः इति यस्य कस्यापि विशिष्य मनुष्याणां विषये वयं पश्यामश्चेत् आदौ मनुष्यः जायते ततः तस्य सत्ता प्रतीयते ततः विपरिणतिः तदनन्तरं वृद्धिः अनन्तरम् अपक्षयः इत्युक्ते मृत्योन्मुखता तदनन्तरं विनाशः इति षड्भावविकाराः भवन्ति एते विकाराः ब्रह्मणि तु न भवन्ति नाम अनित्याः ये पदार्थाः भवन्ति अस्मदादयः घटादयो तत्रैव एते भावविकाराः भवन्ति ब्रह्मणि तु न भवन्ति यथा अनुत्पत्ति इत्यनेन अत्र षड्भावविकारेषु अनुत्पत्ति इत्यनेन जायते अस्ति इति विकारौ निरस्तौ ब्रह्मणः इदं विशेषणम् अनुत्पत्तित्वरूपं विशेषणम् अनुत्पत्तिः इति ब्रह्मणः विशेषणदानात् तस्य उत्पत्तिः नास्ति अस्ति इत्युक्ते सत्तापि नास्ति इति द्वौ विकारौ निरस्तौ अनन्तरम् अवृद्धम् इत्युक्तम् अवृद्धम् इत्यनेन वर्धते इत्यस्य निरासः अनुपजनः इत्यनेन विपरिणामः तत्र निरस्यते एवम् अनपायः इत्यनेन अपचयः निरस्यते अव्ययः इत्यनेन विनाशः परास्तः एतावत् किं जातं ब्रह्मणः पञ्चविशेषणानि दत्तानि एतैः विशेषणैः किं ज्ञायते इत्युक्ते लोके यथा सर्वस्यापि वस्तुनः षट् विकाराः भवन्ति
तद्रीत्या ब्रह्मणि तु एते विकाराः न भवन्ति इति सुस्पष्टम्। अनन्तरम् अनुत्पत्तिः इत्युक्तम्। अनुत्पत्तिर्नाम उत्पत्तिराहित्यम्। अनेन जन्म सत्तारूपौ विकारौ निरस्तौ इदञ्च ब्रह्म विषयकं नित्यत्वं। यावद्व्यवहारम् एकरूपस्थित पदार्थ विषयकं ब्रह्म। यावद्व्यवहारं नाम यावत्पर्यन्तं नाम सर्वोऽपि व्यवहारः यावत्पर्यन्तं तत्र एकरूपस्थित पदार्थ विषयकं ब्रह्म। तत्र भिन्नाः व्यवहाराः नैव भवन्ति। नित्यत्वं नाम न इदमेव किन्तु यस्मिन् विहतेऽपि तद्वृत्ति धर्मः न विहन्यते तदपि नित्यम् इति। एतावता आकृतेः नित्यत्वं साधितम्। अनन्तरम् अत्र प्रसङ्गात् बौद्धार्थः सर्वैरपि अङ्गीकर्तव्य एव इत्यंशः प्रतिपाद्यते। भागवत भाष्यकृता प्रोक्तम् अथवा किं न एतेन इदं नित्यम् इदमनित्यम् इत्यनेन द्रव्यं नित्यम् आकृतिः अनित्या अथवा आकृतिः नित्या द्रव्यमनित्यम् इत्यनेन किं यत् नित्यं तं पदार्थं मत्वा एष विग्रहः क्रियते सिद्धे शब्दे अर्थे संबंधे च इति। नाम अस्माकं तु नैर्भर्यं नास्ति। भवद्भिः द्रव्यस्यैव नित्यत्वम् अभ्युपेयं न आकृतेः इति वा अथवा आकृतेरेव नित्यत्वम् अभ्युपगन्तव्यं न तु व्यक्तेरित्वा नैर्भर्यं नास्ति इति हेतोः इदं नित्यम् इदमनित्यम् इति अस्माकं नैर्भर्यं नास्ति। यत् नित्यं तं पदार्थं मत्वा सिद्धे शब्दे सिद्धे अर्थे सिद्धे संबंधे च विग्रह स्वीक्रियते। नाम नित्यानित्यत्व साधन ग्रहे नास्माकं प्रयोजनम् इति। जाति व्यक्ति आकृतीनां मध्ये यत् नित्यम् इत्युक्ते अत्र नित्यं नाम किं बुद्धि प्रतिभासः शब्दार्थः तत्तदर्थस्य नित्यत्वम् इति। एवञ्च बाह्यः पदार्थः न शाब्दबोध विषयः किन्तु बौद्धः एव अर्थः। अतएव शशशृङ्गादि पदार्थानां नित्यत्वं। वस्तुतः शशशृङ्गम् इति पदं यद् वर्तते एवमेव आकाशकुसुमम् इत्यादिकं नैव भवति। आकाशे कुसुमं नैव भवति, शशशृङ्गं नैव भवति, किन्तु शशशृङ्गम् इति प्रयोगः वर्तते। कथम् इत्युक्ते बाह्यपदार्थस्य शशशृङ्गस्य अभावेपि बुद्धौ स पदार्थः भवति इति हेतोः बौद्धः पदार्थः अत्र स्वीकर्तव्यः। स एव बौद्धः पदार्थः नित्यः। तथा च यस्य अर्थस्य इत्युक्ते जातेर्वा व्यक्तेर्वा आकृतेर्वा नित्यत्वं तस्मिन् अर्थे सिद्धे शब्दे सिद्धे अर्थे सिद्धे संबंधे च इति शब्दस्य अर्थस्य संबंधस्य च पार्थक्येन तत्र विग्रहः स्वीकर्तुं शक्यते। तत्र अस्माकं आग्रहस्तु नास्ति। अयमेव पक्षः अस्मिन्नेव पक्षे एवं रीत्या विग्रहः स्वीकर्तव्यः इति आग्रहस्तु नास्ति। 13। अनन्तरं शब्दार्थसम्बन्धानां नित्यत्वे शङ्का कृता। भोः शब्दाः अर्थाः तत्सम्बन्धाश्च नित्याः इति प्रतिपादितं सिद्धे शब्दार्थसम्बन्धे इति। अस्मिन् सिद्धान्ते किं प्रमाणं? कथं पुनर्ज्ञायते सिद्धः शब्दः अर्थः सम्बन्धश्चेति? किमत्र प्रमाणम् इति चेत् समाधानमुक्तं लोकतः। यत् लोके अर्थम् अर्थमुपादाय शब्दान् प्रयुञ्जते नैषां निर्वृत्तौ यत्रं कुर्वन्ति ये पुनः कार्याः भावाः निर्वृत्तौ तावत् तेषां यत्नः क्रियते। नाम शब्दार्थसम्बन्धानां नित्यत्वं कथं ज्ञायते इत्युक्ते लोकप्रमाणमाश्रित्य ज्ञायते। कथं तद्यथा अत्र रमणीयः लौकिकः दृष्टान्तः।
घटेन कार्यं करिष्यन् कश्चन देवदत्तादिः कुंभकारकुलं गत्वा आह कुरु घटं कार्यमनेन करिष्यामि इति। कुंभकारकुलम् इत्युक्ते कुंभकारगृहं प्रति गच्छति। किमर्थं गच्छति? भोः त्वं घटं कुरु इति। किमर्थं स घटः इत्युक्ते जलानयनादि कार्यार्थम्। अतः घटेन कार्यं कर्तुम् अभिलषन् कश्चन पुरुषः कुंभकारस्य गृहं गत्वा ब्रवीति कुरु घटं कार्यमनेन करिष्यामि इति। न तद्वत् शब्दान् प्रयुक्ष्यमाणः पुरुषः शब्द प्रयोक्त वैयाकरणकुलं गत्वा आह कुरु शब्दान् प्रयोक्ष्ये इति। तावत्येव अर्थमुपादाय शब्दान् प्रयुञ्जते। नाम कुंभकारस्य गृहं गत्वा यथा कुरु घटं कार्यमनेन करिष्यामि इति तं पृच्छति, तदनन्तरं तस्य वचनस्य अनुसारेण सः घटं निर्माति, अयं स्वीकरोति। तद्वत् शब्दप्रयोक्तायः भवति। कोऽपि अस्मिन् लोके शब्दप्रयोक्ता वैयाकरणस्य गृहं गत्वा भो वैयाकरण त्वं शब्दान् कुरु अहं तान् प्रयोक्ष्ये इति नैव वदति। कुतः न वदति इत्युक्ते शब्दाः कर्तुं न शक्याः, तेषाम् अर्थाः अपि निर्मातुं न शक्याः, तत्सम्बन्धोऽपि नित्य एव इति हेतोः शब्दार्थ संबंधानां नित्यत्वं ज्ञायते इति। कथं पुनर्ज्ञायते सिद्धः शब्दः अर्थः संबन्धश्चेतीति या शंका विहिता, सा शंका अनया रीत्या लौकिक दृष्टान्तेन पूरिता। भाष्यकाराणाम् अयम् आशयः अत्र शब्दार्थ संबंधानां नित्यत्वं लोकव्यवहारादेव ज्ञायते इति निश्चीयते अत्र। अनित्येषु अर्थेषु प्रवर्तमानः लोकव्यवहारः अन्यः, नित्येषु अर्थेषु प्रवर्तमानः लोकव्यवहारः अन्यः। इतः पूर्वमुक्तं। नाम अनित्येषु घटादिषु अर्थेषु प्रवर्तमानः लोकव्यवहारः अन्यः इत्युक्ते कुरु घटं कार्यमनेन करिष्यामि इति तादृशः व्यवहारः तत्र घटादिषु। नित्येषु शब्देषु तु सह व्यवहारः नैव भवति, सह व्यवहारः अन्य एव। लोके तं तम् अर्थमादाय तदनुगुणं शब्दानां प्रयोगं कुर्वन्ति मानुषाः। तेषां शब्दानां निष्पादने न कमपि प्रयत्नं कुर्वन्ति। कुतः इति चेत् शब्दव्यवहारः यः अस्ति अनादिसिद्धः सः। अतः अनया रीत्या शब्दार्थ संबंधानां नित्यत्वं निर्णीतं भगवता भाष्यकृता। अत्र पुनः दृष्टान्तः। नाम पूर्वोक्तस्य दृष्टान्तस्य किञ्चित् विवरणं। कश्चन मनुष्यः घटेन जलानयनं कर्तुम् अभिलषन् तं घटं सम्पादयितुं कुलालस्य गृहं गत्वा पृच्छति घटं कुरु, जलानयनं मया कर्तव्यं। तद्वत् शब्दप्रयोगेच्छया कश्चन वैयाकरणगृहं गत्वा न हि वदति शब्दान् प्रयोक्ष्येति। कुतः इत्युक्ते घटादयः अर्थिभिः अन्यतः कुलालादितः आनीयन्ते, तद्रीत्या शब्दास्तु नानेतुं शक्याः। तेषां घटादीनाम् उत्पत्तिः विनाश इत्युभयमपि भवति। शब्दार्थसम्बन्धास्तु घटादयः इव न उत्पत्तिविनाशवन्तः किन्तु नित्याः। अतएव घटादाविव शब्दादौ लोकः न व्यवहरति। अनेन लौकिकदृष्टान्तेन पूर्वोक्तस्य किञ्चित् विस्तरेण विवरणं। शब्दार्थ संबंधानां नित्यत्वं भाष्ये व्यवस्थापितम्। एतावता अद्यतन पाठे ये अंशाः अस्माभिः विचारिताः ते अत्र पुनः स्थूलतः परामृश्यन्ते। शब्दार्थ संबंधे इत्यत्र द्वन्द्व समासे त्रीणि पदानि सन्ति। तत्र सिद्ध शब्देन तदन्वये द्वयी रीतिः। तत्र आद्या रीतिः सिद्धे शब्दे सिद्धे अर्थे सिद्धे संबंधे च इत्यर्थलाभः आद्यायां रीतौ भवति।
द्वितीया रीतिः अर्थानां सम्बन्धः अर्थसम्बन्धः नाम सिद्धे शब्दे सिद्धे अर्थसम्बन्धे च इत्यन्वयः। अस्मिन् अवसरे नित्यत्वं नाम यस्मिन् तत्त्वं न विहन्यते तत् नित्यम् इति। ततः बौद्धपदार्थः स्वीकृतः शशशृङ्गादिषु। अतः बौद्धपदार्थः यः भवति स एव नित्यः, बाह्यः पदार्थस्तु न नित्यः इति निरूपितम्। अन्ते पाठस्य अन्ते कुम्भकार दृष्टान्तेन शब्दार्थसम्बन्धानां नित्यत्वं व्यवस्थापितम् इत्येतावता अद्यतनः पाठः समाप्तिं गतः इति शम्।